सैन्स् अनन्तरं विज्ञानं यदस्ति द्वयोः मध्ये कः सम्बन्धः इत्युक्ते सैन्स् डस् नाट् ईक्वल् टु विज्ञानं, सैन्स् लेस् देन् विज्ञानम् इति अस्माभिः चिन्तनीयं। सैन्स् लेस् देन् विज्ञानम् अर्थः कः? सैन्स् सामान्यमेव, ततोपधिकं विज्ञानम् इति अस्माभिः चिन्तनानुगुणं। कथं तर्हि विज्ञानं नाम किं, ज्ञानं नाम किं, प्रज्ञानं नाम किं, प्रज्ञानं नाम किं? तत् पदत्रये ज्ञानमस्ति। ज्ञानं, विज्ञानं, प्रज्ञानं। ज्ञानं नाम उदाहरणार्थं वदामि, अग्निः दहति इति वाक्यश्रवणमेव ज्ञानम्। तस्य अनुभवः यः अस्ति तद् विज्ञानं। प्रज्ञानं नाम किं यदि चिन्तयामः, प्रज्ञानं नाम किं तस्य उपयोगः न। इहलोके यद् ज्ञानमस्ति तद् ज्ञानं विज्ञानं, परलोके यद् ज्ञानमस्ति तद् प्रज्ञानं। परलोके यद् ज्ञानं वर्तते, परलोकस्य विषये यद् ज्ञानं वर्तते तद् प्रज्ञानम् इति वदामः। तर्हि अस्ति कः अर्थः तर्हि इत्युक्ते आत्मज्ञानम्, आत्मसाक्षात्कारज्ञानं यद् वर्तते तद् प्रज्ञानम् इत्युच्यते। तर्हि संस्कृते किं वर्तते? ज्ञानं वर्तते, विज्ञानं वर्तते, प्रज्ञानं चापि वर्तते इति अस्माकम् अवगन्तव्यं। यद् आधुनिकैः पाश्चात्यैः सैन्स् इति कथ्यते तदपि संस्कृते वर्तते एव। तर्हि कतिविधशास्त्राणि वर्तन्ते संस्कृते इत्युक्ते अनेकानि शास्त्राणि सन्ति। अहम् इतोपि एकं विषयं वक्तुम् इच्छामि। अत्र पश्यतु, ज्ञानं विज्ञानसहितम् इति भगवद्गीतायाः उक्तिः। भगवद्गीतां पठामः चेत् तत्र किमस्ति? अनुभवसहितं वयं ज्ञानं प्राप्तुं शक्नुमः इत्यर्थः। ज्ञानं विज्ञानसहितं। तदेव प्रज्ञानं ब्रह्म इत्यपि कथनमस्ति। केन उक्तम् एतत्?